ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्। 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 ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्।
कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्। ॐ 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 कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्।
ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् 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 ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्
ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्
ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्
ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्
ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम् ॐ कपालमलिकाकान्तं ज्वालापावकलोचनं कपालघटमत्युग्रं कलये कालभैरवम्।